ओम गणाधिपाय नम भूर्भुव स्व धीनां द्वारिधीनाधिगो हवा महे वसो मम आहम जाने गर्भधमात्म जा श्री गर्भधम भूर्भुव गणाधिपादी द्वार देवताभ्यो नम सर्वोपचाराधे गंधाक्त पुष्पा समर्पया मे पूजया मे नमस्कोमी नम ॐ स्वर्वविघ्नविना ओं भूर्भवस्व ओमऋगिवेदाय नमः ॐ यजुर्वेदाय नमः ॐ सामवेदाय नमः ॐ मधद्वेदाय नमः भूर्भवस्व दारदेवताभ्यो नमो नमः चः सः न्दमे गौरे नारि नानालङ्कारि सम्पति गमनेभम् पार्वतीशम् नमामि शाङ्कालम् भुजशयनम् वाचनम् प्रकृत्य Obrigado.